ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य द्वाविंशः पाठः। द्वाविंशः अकारान्तः पुल्लिङ्गः द्वाविंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। द्वाविंशः विशेषणं पाठः विशेष्यः। द्वौ च विंशतिश्च द्वाविंशतिः द्वाविंशतेः पूर्णः द्वाविंशः। 22वां पाठ। अगम्या विधि योजना। अगम्या आकारान्तः स्त्रीलिङ्गः अगम्या शब्दः प्रथमा विभक्तिः एकवचनं। विधि योजना आकारान्तः स्त्रीलिङ्गः विधि योजना शब्दः प्रथमा विभक्तिः एकवचनम्। अगम्या विशेषणं विधि योजना विशेष्यः। गन्तुं योग्या गम्या न गम्या अगम्या। विधेः योजना विधि योजना। विधि की योजना अगम्य है। अतः कदाचित् चत्वारः पुरुषाः भार्याभिः सह नौकविहारार्थं प्रभाते प्रस्थिताः। अथ अव्ययः कश्चित् कदाचित् अव्ययः चत्वारः। रेफान्तपुल्लिङ्ग चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं पुरुषाः अकारान्तः पुल्लिङ्गः पुरुषशब्दः प्रथमा विभक्तिः बहुवचनं। भार्याभिः आकारान्तः स्त्रीलिङ्गः भार्याशब्दः तृतीया विभक्तिः बहुवचनं। सः अव्ययः नौकाविहारार्थम्। अव्ययः प्रभाते अकारान्तः पुल्लिङ्गः प्रभातशब्दः सप्तमी विभक्तिः एकवचनं। प्रस्थिताः अकारान्तः पुल्लिङ्गः प्रस्थितशब्दः प्रथमा विभक्तिः बहुवचनं। चत्वारः विशेषणं पुरुषाः विशेष्यः। नौकायाः विहारः नौकाविहारः। नौकाविहारस्य अर्थं नौकाविहारार्थं। प्रकृष्टः भातः प्रभातः। प्रकर्षेण स्थिताः प्रस्थिताः। किसी समय चार पुरुष पत्नियों के साथ नौका विहार करने के लिए प्रातःकाल प्रस्थान किए। नौकाशयं गत्वा तैर्नाविकेन सह कृतः समयः। नौकाशयम् अकारान्तः पुल्लिङ्गः नौकाशय शब्दः द्वितीया विभक्तिः एकवचनं। गत्वा अव्ययः तैः सर्वनामपुल्लिङ्गः तत् शब्दः तृतीया विभक्तिः बहुवचनं। नाविकेन अकारान्तः पुल्लिङ्गः नाविकशब्दः तृतीया विभक्तिः एकवचनं। सः अव्ययः कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनं। समयः अकारान्तः पुल्लिङ्गः समयशब्दः प्रथमा विभक्तिः एकवचनं। कृतः विशेषणं समयः विशेष्यः। नौकायाः आशयः नौकाशय तं नौकाशयम्। उनके द्वारा नौकाशय को जाकर नाविक के साथ नियम किया गया। योजनद्वयस्यान्तरे वर्तते यत् किमपि द्वीपं तत्र गत्वा पुनर्निवर्तितव्यं सन्ध्याकाले। योजनद्वयस्य अकारान्तः नपुंसकलिङ्ग योजनद्वयशब्दः षष्ठी विभक्तिः एकवचनम्। अन्तरे अव्ययः वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः द्वीपम् अकारान्तः नपुंसकलिङ्ग द्वीपशब्दः प्रथमा विभक्तिः एकवचनं। तत्र अव्ययः गत्वा अव्ययः पुनः अव्ययः निवर्तितव्यम् अकारान्तः नपुंसकलिङ्ग निवर्तितव्यशब्दः प्रथमा विभक्तिः एकवचनं। सन्ध्याकाले अकारान्तः पुल्लिङ्गः सन्ध्याकालशब्दः सप्तमी विभक्तिः एकवचनं। यत् किं विशेषणे द्वीपं विशेष्यः। योजनयोः द्वयं योजनद्वयं तस्य योजनद्वयस्य। सन्ध्यायाः कालः सन्ध्याकालः तस्मिन् सन्ध्याकाले। दो योजन के अंदर जो कोई भी द्वीप है वहाँ जाकर संध्या काल में पुनः लौटना चाहिए। तदर्थं च दातव्याः 10 रूप्यकाः इति। तदर्थम् अव्ययः च अव्ययः दातव्याः
आकारान्तः स्त्रीलिङ्गः दातव्या शब्दः प्रथमा विभक्तिः बहुवचनं 10 रूप्यकाः। आकारान्तः स्त्रीलिङ्गः 10 रूप्यका शब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः। उसके लिए 10 रुपये देने योग्य है। ततः स्वेषु स्वेषु आसनेषु यदा ते सर्वे नौकायाम् उपविष्टास्तदा तेन नाविकेन चालिता सा अग्निनौका। ततः अव्ययः स्वेषु अकारान्तः नपुंसकलिङ्गः स्वशब्दः सप्तमी विभक्तिः बहुवचनं आसनेषु अकारान्तः नपुंसकलिङ्गः आसनशब्दः सप्तमी विभक्तिः बहुवचनं यदा अव्ययः ते सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनामपुल्लिङ्गः सर्वशब्दः प्रथमा विभक्तिः बहुवचनं नौकायाम् आकारान्तः स्त्रीलिङ्गः नौका शब्दः सप्तमी विभक्तिः एकवचनम् उपविष्टाः अकारान्तः पुल्लिङ्गः उपविष्टशब्दः प्रथमा विभक्तिः बहुवचनं तदा अव्ययः तेन सर्वनामपुल्लिङ्गः तत् शब्दः तृतीया विभक्तिः एकवचनं नाविकेन अकारान्तः पुल्लिङ्गः नाविकशब्दः तृतीया विभक्तिः एकवचनं चालिता आकारान्तः स्त्रीलिङ्गः चालिता शब्दः प्रथमा विभक्तिः एकवचनं सा सर्वनामस्त्रीलिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनम् अग्निनौका आकारान्तः स्त्रीलिङ्गः अग्निनौका शब्दः प्रथमा विभक्तिः एकवचनं। स्वेषु विशेषणम् आसनेषु विशेष्यः तेन विशेषणं नाविकेन विशेष्यः चालिता सा विशेषणे अग्निनौका विशेष्यः। अग्नेः नौका अग्निनौका। उसके बाद जब वे सब नौका में अपने अपने आसनों पर बैठे तब उस नाविक के द्वारा वह अग्निनौका चलाई गई। तस्या अंतर्भागश्चित्रितो विभूषितश्चासीत् तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनम् अंतर्भागः अकारान्तः पुल्लिङ्गः अंतर्भागशब्दः प्रथमा विभक्तिः एकवचनं चित्रितः अकारान्तः पुल्लिङ्गः चित्रितशब्दः प्रथमा विभक्तिः एकवचनं विभूषितः अकारान्तः पुल्लिङ्गः विभूषितशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः आसीत् असभुविधातुः लङ्लकार प्रथमपुरुषः एकवचनं। चित्रितः विभूषितः विशेषणे अंतर्भागः विशेष्यः। उसका अंदर का भाग चित्रित और विभूषित था। तत्रासन कतिपयान्यालेख्यानि पृथिव्या रेखारूपपत्राणि दिशा निर्णयस्य यंत्राणि गुरूणि वलयानि च। तत्र अव्ययः आसन असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं कतिपयानि अकारान्तः नपुंसकलिङ्गः कतिपय शब्दः प्रथमा विभक्तिः बहुवचनम् आलेख्यानि अकारान्तः नपुंसकलिङ्गः आलेख्य शब्दः प्रथमा विभक्तिः बहुवचनं पृथिव्याः ईकारान्तः स्त्रीलिङ्गः पृथिवी शब्दः षष्ठी विभक्तिः एकवचनं रेखारूपपत्राणि अकारान्तः नपुंसकलिङ्गः रेखारूपपत्र शब्दः प्रथमा विभक्तिः बहुवचनं दिशानिर्णयस्य अकारान्तः पुल्लिङ्गः दिशानिर्णय शब्दः षष्ठी विभक्तिः एकवचनं यन्त्राणि अकारान्तः नपुंसकलिङ्गः यन्त्रशब्दः प्रथमा विभक्तिः बहुवचनं गुरूणि उकारान्तः नपुंसकलिङ्गः गुरुशब्दः प्रथमा विभक्तिः बहुवचनं वलयानि अकारान्तः नपुंसकलिङ्गः वलयशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः। कतिपयानि विशेषणम् आलेख्यानि विशेष्यः। गुरूणि विशेषणं वलयानि विशेष्यः। आसमन्ताल्लेख्यम् आलेख्यं तानि आलेख्यानि रेखायाः रूपं रेखारूपं रेखारूपस्य पत्रं रेखारूपपत्रं तानि रेखारूपपत्राणि दिशायाः निर्णयः दिशानिर्णयः तस्य दिशानिर्णयस्य। वहाँ कुछ चित्र पृथ्वी के रेखारूप पत्र दिशा निर्णय यंत्र और भारी वलय थे। एतानि वस्तूनि सर्वान् कोऽपि युवा अदर्शयत् तेषां प्रयोजनं च अकथयत्। एतानि सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं वस्तूनि उकारान्तः नपुंसकलिङ्ग वस्तुशब्दः द्वितीया विभक्तिः बहुवचनं सर्वान् सर्वनाम पुल्लिङ्ग सर्वशब्दः द्वितीया विभक्तिः बहुवचनं कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः युवा
नकारान्तः पुल्लिङ्गः युवन् शब्दः प्रथमा विभक्तिः एकवचनम् अदर्शयत् त्रिशिर् दर्शि धातुः लङ् लकार प्रथमपुरुषः एकवचनं तेषां सर्वनाम नपुंसकलिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनं प्रयोजनम् अकारान्तः नपुंसकलिङ्ग प्रयोजन शब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः अकथयत् कथवाक्यप्रबन्धे धातुः लङ् लकार प्रथमपुरुषः एकवचनम् एतानि विशेषणं वस्तूनि विशेष्यः कः विशेषणं युवा विशेष्यः कोई युवक इन सब वस्तुओं को दिखाया और उनके प्रयोजन को कहा। अनन्तरम अपरो युवा वदति स्म। अनन्तरम अव्ययः अपरः सर्वनाम पुल्लिंग अपर शब्दः प्रथमा विभक्तिः एकवचनं युवा नकारान्तः पुल्लिङ्गः युवन् शब्दः प्रथमा विभक्तिः एकवचनं वदति वदव्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनं स्म अव्ययः अपरः विशेषणं युवा विशेष्यः। बाद में दूसरा युवक बोलता था अहो रमणीयं तद दृश्यम अहो अव्ययः रमणीयम् अकारान्तः नपुंसकलिङ्ग रमणीय शब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं दृश्यम् अकारान्तः नपुंसकलिङ्ग दृश्य शब्दः प्रथमा विभक्तिः एकवचनं रमणीयं तत् विशेषणं दृश्यं विशेष्यः। ओहो वह रमणीय दृश्य पश्यत भोः तं बलाकानां समूहं पश्यत दृशिर्प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः बहुवचनं भोः अव्ययः तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं बलाकानाम् अकारान्तः पुल्लिङ्गः बलाकशब्दः षष्ठी विभक्तिः बहुवचनं समूहम् अकारान्तः पुल्लिङ्गः समूह शब्दः द्वितीया विभक्तिः एकवचनं तं विशेषणं समूहं विशेष्यः। उस बगलों के समूह को देखो श्वेतं वस्त्रं ननु सागरस्य पृष्ठभागे प्रसारितम् अस्ति इति। श्वेतम् अकारान्तः नपुंसकलिङ्ग श्वेतशब्दः प्रथमा विभक्तिः एकवचनं वस्त्रम् अकारान्तः नपुंसकलिङ्ग वस्त्रशब्दः प्रथमा विभक्तिः एकवचनं ननु अव्ययः सागरस्य अकारान्तः पुल्लिङ्गः सागरशब्दः षष्ठी विभक्तिः एकवचनं पृष्ठभागे अकारान्तः पुल्लिङ्गः पृष्ठभागशब्दः सप्तमी विभक्तिः एकवचनं प्रसारितम् अकारान्तः नपुंसकलिङ्ग प्रसारितशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति असबहुवी धातुः लट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। श्वेतं विशेषणं वस्त्रं विशेष्यः प्रसारितं विशेषणं पृष्ठश्चासो भागश्च पृष्ठभागः तस्मिन् पृष्ठभागे समुद्र के पृष्ठभाग में सफ़ेद वस्त्र फैला हुआ है ऐसा। तत्र यावत् ते सर्वे दृष्टिमकुर्वन् तावत् सहसैव आकाशे युगपद् उड्डयन्त ताः बलाकाः। तत्र अव्ययः यावत् अव्ययः ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं दृष्टिम् इकारान्तः स्त्रीलिङ्गः दृष्टिशब्दः द्वितीया विभक्तिः एकवचनम् अकुर्वन् डुक्रीयकरणे धातुः लङ् लकार प्रथमपुरुषः बहुवचनं तावत् अव्ययः सहसा अव्ययः एव अव्ययः आकाशे अकारान्तः पुल्लिङ्गः आकाशशब्दः सप्तमी विभक्तिः एकवचनं युगपत् अव्ययः उदडयन्त उत्पूर्वक डीङ् विहाय सागतौ धातुः लङ् लकार प्रथमपुरुषः बहुवचनं ताः सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं बलाकाः आकारान्तः स्त्रीलिङ्गः बलाका शब्दः प्रथमा विभक्तिः बहुवचनं ताः विशेषणं बलाकाः विशेष्यः। वहाँ जैसे ही वे सब दृष्टि डाले वैसे ही अकस्मात वे बगुले एक साथ आकाश में उड़े। तद्वीक्ष्य एकतमा प्रमदा उच्चैः अवदत्। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः एकतमा आकारान्तः स्त्रीलिङ्गः एकतमा शब्दः
प्रथमा विभक्तिः एकवचनं प्रमदा। आकारान्तः स्त्रीलिङ्गः प्रमदा शब्दः प्रथमा विभक्तिः एकवचनम् उच्चैः अव्ययः अवदत्। वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। एकतमा विशेषणं प्रमदा विशेष्यः। उसको देखकर एक युवती ऊंचा बोली, अहो उद्धूतं खलु तद्वस्त्रं पवनेन नभसि इति। अहो अव्ययः उद्धूतम् अकारान्तः नपुंसकलिङ्ग उद्धूत शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं वस्त्रम् अकारान्तः नपुंसकलिङ्ग वस्त्र शब्दः प्रथमा विभक्तिः एकवचनं पवनेन अकारान्तः पुल्लिङ्गः पवन शब्दः तृतीया विभक्तिः एकवचनं नभसि सकारान्तः नपुंसकलिङ्ग नभस् शब्दः सप्तमे विभक्तिः एकवचनम् इति अव्ययः। उद्धूतं तत् विशेषणे वस्त्रं विशेष्य। ओह वह वस्त्र वायु के द्वारा आकाश में उड़ गया है। एतादृशैः संलापैः आनन्दितं सर्वेषां चित्तम्। एतादृशैः अकारान्तः पुल्लिङ्गः एतादृश शब्दः तृतीया विभक्तिः बहुवचनं संलापैः अकारान्तः पुल्लिङ्गः संलाप शब्दः तृतीया विभक्तिः बहुवचनम् आनन्दितम् अकारान्तः नपुंसकलिङ्ग आनन्दित शब्दः प्रथमा विभक्तिः एकवचनं सर्वेषां सर्वनाम पुल्लिङ्ग सर्वशब्दः षष्ठी विभक्तिः बहुवचनं चित्तम् अकारान्तः नपुंसकलिङ्ग चित्तशब्दः प्रथमा विभक्तिः एकवचनम्। एतादृशैः विशेषणं संलापैः विशेष्य। आनन्दितं विशेषणं चित्तं विशेष्यः। इस प्रकार के वार्तालापों से उनका चित्त आनंदित हुआ। अत्रांतरे सार्धयोजनमागता सा तरणी। अत्रांतरे अव्ययः सार्धयोजनम् अकारान्तः नपुंसकलिङ्ग सार्धयोजन शब्दः द्वितीया विभक्तिः एकवचनम् आगता आकारान्तः स्त्रीलिङ्गः आगता शब्दः प्रथमा विभक्तिः एकवचनं सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं तरणी ईकारान्तः स्त्रीलिङ्गः तरणी शब्दः प्रथमा विभक्तिः एकवचनम्। आगता सा विशेषणे तरणी विशेष्यः। अर्थेन सह सार्धः सार्धश्चासौ योजनं च सार्धश्चादः योजनं च सार्धयोजनं तत् सार्धयोजनम्। इसी बीच वह नौका 1.5 योजन तक आई। समीपमेव तैर्दृष्टः कश्चित् विशालः प्रस्तरः। समीपम् अकारान्तः नपुंसकलिङ्ग समीप शब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः तैः सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः बहुवचनं दृष्टः अकारान्तः पुल्लिङ्गः दृष्ट शब्दः प्रथमा विभक्तिः एकवचनं कश्चित् अव्ययः विशालः अकारान्तः पुल्लिङ्गः विशाल शब्दः प्रथमा विभक्तिः एकवचनं प्रस्तरः अकारान्तः पुल्लिङ्गः प्रस्तर शब्दः प्रथमा विभक्तिः एकवचनम्। दृष्टः कश्चित् विशालः विशेषणानि प्रस्तरः विशेष्यः। पास में ही उनके द्वारा कोई विशाल पत्थर देखा गया। यदा तस्य सविधे प्राप्ता नौका तदा ते तत्र अवतीर्णाः सर्वे। यदा अव्ययः तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं सविधे अकारान्तः नपुंसकलिङ्ग सविध शब्दः सप्तमी विभक्तिः एकवचनं प्राप्ता आकारान्तः स्त्रीलिङ्गः प्राप्ता शब्दः प्रथमा विभक्तिः एकवचनं नौका आकारान्तः स्त्रीलिङ्गः नौका शब्दः प्रथमा विभक्तिः एकवचनं तदा अव्ययः ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं तत्र अव्ययः अवतीर्णाः अकारान्तः पुल्लिङ्गः अवतीर्ण शब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं। प्राप्ता विशेषणं नौका विशेष्यः। जब नौका उसके समीप प्राप्त हुई तब वे सब वहाँ उतरे। तद् रमणीयं स्थलं वीक्ष्य उपाहारं कर्तुं तत्रैव उपविष्टाश्च। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं रमणीयम् अकारान्तः नपुंसकलिङ्ग रमणीय शब्दः द्वितीया विभक्तिः एकवचनं स्थलम् अकारान्तः नपुंसकलिङ्ग स्थल शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः उपाहारम्
अकारान्तः पुल्लिङ्गः उपहारशब्दः द्वितीया विभक्तिः एकवचनं कर्तुम् अव्ययः तत्र अव्ययः एव अव्ययः उपविष्टाः अकारान्तः पुल्लिङ्गः उपविष्टशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः तत् रमणीयं विशेषणे स्थलं विशेष्यः उस रमणीय स्थल को देखकर उपहार करने के लिए वहीं पर बैठ गए। उपाहारः यावदर्धसमाप्तः अभवत् तावत् किञ्चित् किञ्चित् असर्पत् स प्रस्तरः। उपाहारः अकारान्तः पुल्लिङ्गः उपाहारशब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः अर्धसमाप्तः अकारान्तः पुल्लिङ्गः अर्धसमाप्तशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः किञ्चित् अव्ययः असर्पत् सृप्लृगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं प्रस्तरः अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः प्रथमा विभक्तिः एकवचनम् अर्धसमाप्तः विशेषणम् उपाहारः विशेष्यः सः विशेषणं प्रस्तरः विशेष्यः अर्धः समाप्तः अर्धसमाप्तः जितने में भोजन आधा समाप्त हुआ उतने में वह पत्थर थोड़ा थोड़ा हिला। किम्नु खलु भो एतदिति सर्वैरेव सममुदीरितं किम् अव्ययः नु अव्ययः खलु अव्ययः भो अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः सर्वैः सर्वनाम पुल्लिङ्ग सर्वशब्दः तृतीया विभक्तिः बहुवचनम् एव अव्ययः समम् अव्ययः उदीरितम् आकारान्तः नपुंसकलिङ्ग उदीरितशब्दः प्रथमा विभक्तिः एकवचनम्। यह क्या है ऐसा सबके द्वारा एक समान कांपा गया। अचिरादेव अखिलः सह प्रस्तरः न्यमज्जत् सहसैव जले। अचिरात् अव्ययः अखिलः अकारान्तः पुल्लिङ्गः अखिलशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं प्रस्तरः अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः प्रथमा विभक्तिः एकवचनं न्यमज्जत् निपूर्वक तुमस्जो शुद्धौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं सहसा अव्ययः एव अव्ययः जले अकारान्तः नपुंसकलिङ्ग जलशब्दः सप्तमी विभक्तिः एकवचनम्। अखिलः सह विशेषणे प्रस्तरः विशेष्यः। शीघ्र ही वह सारा पत्थर अकस्मात् ही जल में डूबा। हा कष्टं मग्नाः स्मः इति तेषां नरनारीणाम् आक्रोशः तेन पोतवाहेन श्रुतः। हा अव्ययः कष्टम् अकारान्तः नपुंसकलिङ्ग कष्टशब्दः प्रथमा विभक्तिः एकवचनं मग्नाः अकारान्तः पुल्लिङ्गः मग्नशब्दः प्रथमा विभक्तिः बहुवचनं स्म अव्ययः इति अव्ययः तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनं नरनारीणाम् ईकारान्तः स्त्रीलिङ्गः नरनारी शब्दः षष्ठी विभक्तिः बहुवचनं आक्रोश अकारान्तः पुल्लिङ्गः आक्रोशशब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं पोतवाहेन अकारान्तः पुल्लिङ्गः पोतवाह शब्दः तृतीया विभक्तिः एकवचनं श्रुतः अकारान्तः पुल्लिङ्गः श्रुतशब्दः प्रथमा विभक्तिः एकवचनं तेन विशेषणं पोतवाहेन विशेष्यः। पोतं वहति इति पोतवाहः तेन पोतवाहेन। हाँ कष्ट है हम सब डूब गए हैं ऐसा उन नर नारियों का आक्रोश उस नाविक के द्वारा सुना गया। शीघ्रतमं स स्वसेवकैः सह जले अवापतत् ताः मृतप्रायाः अबलास्तरण्यां क्रमेण आक्षिपच्च। शीघ्रतमम् अकारान्तः नपुंसकलिङ्ग शीघ्रतमशब्दः द्वितीया विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं स्वसेवकैः अकारान्तः पुल्लिङ्गः स्वसेवकशब्दः तृतीया विभक्तिः एकवचनं बहुवचनं सः अव्ययः जले अकारान्तः नपुंसकलिङ्ग जलशब्दः सप्तमी विभक्तिः एकवचनम् अवापतत् अवपूर्वक पत्रलृ गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं ताः सर्वनाम स्त्रीलिङ्ग तत् शब्दः द्वितीया विभक्तिः बहुवचनं मृतप्रायाः आकारान्तः स्त्रीलिङ्गः मृतप्रायशब्दः द्वितीया विभक्तिः बहुवचनम् अबलाः
आकारान्तः स्त्रीलिङ्गः अबला शब्दः द्वितीया विभक्तिः बहुवचनं तरण्याम्। ईकारान्तः स्त्रीलिङ्गः तरणी शब्दः सप्तमी विभक्तिः एकवचनं क्रमेण अकारान्तः पुल्लिङ्गः क्रमशब्दः तृतीया विभक्तिः एकवचनम् अक्षिपत् क्षिपत् प्रेरणेन धातुः लङ् लकार प्रथमपुरुषः एकवचनं। ताः मृतप्रायाः विशेषणे अबलाः विशेष्यः। शीघ्र ही वह अपने सेवकों के साथ जल में कूदा और उन मृतप्राय अबलाओं को नौका में क्रम से फेंका। तेषां यूनामपि पोतमारोढुं साहाय्यम् अकरोत्। तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं यूनां। नकारान्तः पुल्लिङ्गः युवन् शब्दः षष्ठी विभक्तिः बहुवचनं अपि अव्ययः पोतम् अकारान्तः पुल्लिङ्गः पोतशब्दः द्वितीया विभक्तिः एकवचनम् आरोढुम् अव्ययः साहाय्यम् अकारान्तः नपुंसकलिङ्गः साहाय्य शब्दः द्वितीया विभक्तिः एकवचनम् अकरोत् डुक्करीकरणे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तेषां विशेषणं यूनां विशेष्यः। और उन युवकों का भी जहाज चढ़ने के लिए सहायता किया। ततः तेन नाविकेन नगरं प्रति निवर्तिता सा नौः। ततः अव्ययः तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं नाविकेन। अकारान्तः पुल्लिङ्गः नाविकशब्दः तृतीया विभक्तिः एकवचनं नगरम्। अकारान्तः नपुंसकलिङ्ग नगरशब्दः द्वितीया विभक्तिः एकवचनं प्रति अव्ययः निवर्तिता। आकारान्तः स्त्रीलिङ्गः निवर्तिता शब्दः प्रथमा विभक्तिः एकवचनं सा सर्वनाम स्त्रीलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं नौः। औकारान्तः स्त्रीलिङ्गः नौ शब्दः प्रथमा विभक्तिः एकवचनं। उसके बाद उस नाविक के द्वारा वह नौका नगर की ओर मोड़ दी गई। अनन्तरं लब्धसंज्ञासु तासु युवतिषु कोऽपि युवा ब्रवीत्। अनन्तरम् अव्ययः लब्धसंज्ञासु आकारान्तः स्त्रीलिङ्गः लब्धसंज्ञा शब्दः सप्तमी विभक्तिः बहुवचनं तासु सर्वनाम स्त्रीलिङ्ग तत्शब्दः सप्तमी विभक्तिः बहुवचनं युवतिषु। इकारान्तः स्त्रीलिङ्गः युवतिशब्दः सप्तमी विभक्तिः बहुवचनं कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः युवा। नकारान्तः पुल्लिङ्गः युवन् शब्दः प्रथमा विभक्तिः एकवचनम् अब्रवीत्। ब्रूयि व्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। लब्धसंज्ञासु तासु विशेषणे युवतिषु विशेष्यः। कः विशेषणं युवा विशेष्यः। लब्धा संज्ञा यया सा लब्धसंज्ञा तासु लब्धसंज्ञासु। उन युवतियों के चेतना को प्राप्त हो जाने पर कोई युवा बोला अहो विचित्रा देवगतिः। अहो अव्ययः विचित्रा। आकारान्तः स्त्रीलिङ्गः विचित्रा शब्दः प्रथमा विभक्तिः एकवचनं दैवगतिः। इकारान्तः स्त्रीलिङ्गः दैवगतिशब्दः प्रथमा विभक्तिः एकवचनं। विचित्रा विशेषणं दैवगतिः विशेष्यः। ओहो दैवगति विचित्र है। एकतमा वनिता अपृच्छत्। एकतमा आकारान्तः स्त्रीलिङ्गः एकतमा शब्दः प्रथमा विभक्तिः एकवचनं वनिता। आकारान्तः स्त्रीलिङ्गः वनिता शब्दः प्रथमा विभक्तिः एकवचनम् अपृच्छत्। पृच्छन् जीप्सायां धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। एकतमा विशेषणं वनिता विशेष्यः। एक युवती पूछी कथं स कृष्णप्रस्तरः सहसैव चलितः स्वस्थानादिति। कथम अव्ययः सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं कृष्णप्रस्तरः। अकारान्तः पुल्लिङ्गः कृष्णप्रस्तर शब्दः प्रथमा विभक्तिः एकवचनं सहसा। अव्ययः एव अव्ययः चलितः। अकारान्तः पुल्लिङ्गः चलित शब्दः प्रथमा विभक्तिः एकवचनं स्वस्थानात्। अकारान्तः नपुंसकलिङ्गः स्वस्थान शब्दः पंचमी विभक्तिः एकवचनम् इति अव्ययः। सः विशेषणं कृष्णप्रस्तरः विशेष्यः। चलितः विशेषणं कृष्णश्चासो प्रस्तरश्च कृष्णप्रस्तरः। स्वस्य स्थानं स्वस्थानं तस्मात् स्वस्थानात्। वह काला पत्थर कैसे अपने स्थान से अकस्मात् ही हिला। स नाविकः प्रत्यभाषत। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं नाविकः। अकारान्तः पुल्लिङ्गः नाविकशब्दः प्रथमा विभक्तिः एकवचनं
प्रत्यभाषत प्रतिपूरक भाषा व्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः विशेषणं नाविकः विशेष्यः। वह नाविक प्रत्युत्तर दिया। नासौ प्रस्तरः परं विशालस्य कस्यापि कूर्मस्य पृष्ठमेव। न अव्ययः असौ सर्वनामपुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। प्रस्तरः अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः प्रथमा विभक्तिः एकवचनं। परम् अव्ययः विशालस्य अकारान्तः पुल्लिङ्गः विशालशब्दः षष्ठी विभक्तिः एकवचनं। कस्य सर्वनामपुल्लिङ्गः किं शब्दः षष्ठी विभक्तिः एकवचनं। अपि अव्ययः कूर्मस्य अकारान्तः पुल्लिङ्गः कूर्मशब्दः षष्ठी विभक्तिः एकवचनं। पृष्ठम् अकारान्तः नपुंसकलिङ्गः पृष्ठशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः। असौ विशेषणं प्रस्तरः विशेष्यः। विशालस्य कस्य विशेषणे कूर्मस्य विशेष्यः। वह पत्थर नहीं पर किसी विशाल कछुए का पीठ है, ऐसा। अहमपि मोहितः तस्य दर्शनेन प्रथममिति। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः मोहितः अकारान्तः पुल्लिङ्गः मोहितशब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। दर्शनेन अकारान्तः नपुंसकलिङ्ग दर्शनशब्दः तृतीया विभक्तिः एकवचनं। प्रथमम् अकारान्तः नपुंसकलिङ्ग प्रथमशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। मैं भी पहले उसके दर्शन से मोहित हुआ हूँ। तदाकर्ण्य सर्वैस्तारस्वरेण उद्घोषितं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। आकर्ण्य अव्ययः। सर्वैः सर्वनाम पुल्लिङ्ग सर्वशब्दः तृतीया विभक्तिः बहुवचनं। तारस्वरेण अकारान्तः पुल्लिङ्गः तारस्वरशब्दः तृतीया विभक्तिः एकवचनम्। उद्घोषितम् अकारान्तः नपुंसकलिङ्ग उद्घोषितशब्दः प्रथमा विभक्तिः एकवचनम्। उसको सुनकर सभी के द्वारा एक स्वर से उद्घोषणा की गई। अहो बृहत्तमः असौ कच्छपः। अहो अव्ययः बृहत्तमः अकारान्तः पुल्लिङ्गः बृहत्तमशब्दः प्रथमा विभक्तिः एकवचनम्। असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। कच्छपः अकारान्तः पुल्लिङ्गः कच्छपशब्दः प्रथमा विभक्तिः एकवचनं। बृहत्तमः असौ विशेषणे कच्छपः विशेष्यः। ओहो वह कछुआ बहुत बड़ा है। अद्भुता खलु सृष्टिः ईश्वरस्य इति। अद्भुता आकारान्तः स्त्रीलिङ्गः अद्भुता शब्दः प्रथमा विभक्तिः एकवचनं। खलु अव्ययः सृष्टिः इकारान्तः स्त्रीलिङ्गः सृष्टिशब्दः प्रथमा विभक्तिः एकवचनम्। ईश्वरस्य आकारान्तः पुल्लिङ्गः ईश्वरशब्दः षष्ठी विभक्तिः एकवचनम् इति अव्ययः। अद्भुता विशेषणं सृष्टिः विशेष्यः। ईश्वर की सृष्टि अद्भुत है, ऐसा। इति 22वां पाठः।